श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। अद्य वयं जटायुमोक्षः इति नाटकं प्रदर्शयामः। पञ्चवटी गमनमार्गे रामलक्ष्मणसीताः जटायुषं पश्यन्ति। सः आत्मानं विनतायाः पुत्रस्य अरुणस्य पुत्रः इति परिचाययति। पञ्चवट्यां यदा सीता एकाकिनी भवति तदा तां रक्षामि इति उक्त्वा तैः साकं गच्छति सः जटायुः। पर्णशालायाः समीपे वृक्षे निवसति च। अग्रे किं भविष्यति इति पश्यामः। राम राम जय राजा राम, राम राम जय सीता राम। देवी, किं भयानकात् दण्डकारण्यात् ते भीतिः जायते? आर्यपुत्र, भवान् मम समीपे अस्ति, तर्हि किमर्थं भीतिः? देवी, कापि चिन्ता त्वां बाधते इव दृश्यते। आम् आर्यपुत्र, मिथिलायां मृगाः पक्षिणः च मम सुहृदः आसन्। अत्र तादृशः न कोऽपि उपलब्धः। वैदेही, चिन्ता मास्तु, कालेन सर्वं भविष्यति। मारीचमातुला, भो मारीचमातुला। अहो रावण, अन्तः आगच्छ। बहुकालेभ्यः मेलनमेव न जातं। वद, किम् इच्छसि? रामलक्ष्मणसीताः दण्डकारण्ये एव वासं कुर्वन्तः सन्ति। भवान् मायामृगः भूत्वा तत्र गच्छतु। सीता यदि तं पश्यति सा अवश्यं ग्रहीतुं प्रयत्नं करोति। मम समीपे तदनन्तरम् एकः उपायः अस्ति। अहं तस्याः अपहरणं करोमि। न समीचीनं रावण। मम वचनं शृणु। यथा मया उक्तं तथा कुरु, अन्यथा। अस्तु रावण, अहं भवता यदुक्तं तदेव करोमि। आर्यपुत्र, तं मृगमानयति वा मम कृते? एतादृशं मृगम् अहं कदापि न दृष्टवती। अस्तु, अहं मृगम् आनयामि। लक्ष्मण, धन्योऽस्मि राम। लक्ष्मण, आर्यपुत्रस्य रोदनमिव श्रूयते। गत्वा अवलोकय। देवी, मा बिभेतु भवति। रामस्य किमपि अमङ्गलं न भवति। किम् अमङ्गलमिति वदसि? शृणु मम आज्ञां। सर्वं वृत्तान्तं ज्ञात्वा आर्यपुत्रेण सह आगच्छ। अस्तु तर्हि, एवं करोमि। ज्येष्ठे, प्रविशतु भवती। इदं मान्त्रिकावरणम्। अत्र कोऽपि भवतीं स्पर्ष्टुं न शक्नोति। अहं वनं गच्छामि, अग्रजेन सह आगमिष्यामि। तथास्तु। लक्ष्मणः रामम् अन्वेष्टुम् अरण्यं गतवान्। तदानीं रावणद्वौ आगतौ, भिक्षुरावणः, रावणः च। भवती भिक्षां देहि, भवती भिक्षां देहि। एषा एव सा श्रीरामस्य धर्मपत्नी, अप्रतिमसुन्दरी नवयौवना। भवती भिक्षां देहि, भवती भिक्षां देहि। किमपि उक्तं वा तत्र भवता? न अधिकं किमपि। अनुचितं परस्त्रीमात्रवासस्थाने अधिककालम् अवस्थातुम् इति। अतः शीघ्रं भिक्षां देहि। तथास्तु। शून्यमिदं स्थानं रामस्य आगमनात् पूर्वम् एतां लङ्कां नयामि।
अनिच्छन्तीं स्पृशामि चेत् हतः भवामि इति शापग्रस्तो अस्मि। अतः एतां निश्चेतनां करोमि। स्वीकरोतु विप्रश्रेष्ठ। भिक्षाम् एवं स्वीकर्तुं न शक्यते। बहिः आगच्छतु देवी। बहिः आगच्छामि वा न वा? लक्ष्मणः मास्तु इति उक्तवान् आसीत्। अस्तु, अहं बहिः गत्वा भिक्षां दास्यामि। भिक्षां स्वीकरोतु। त्यज मां, त्यज माम्। सीतायाः आर्तनादं श्रूयते। हे नीच, परदार अपहारक, वैदेहीं मुञ्च, नो चेत् युद्धार्थं सिद्धः भवतु। अहम् अस्मि, चिन्ता मास्तु सीता। मम दौर्भाग्येण पक्षिराजः हतः। हे राम, हे लक्ष्मण, त्राहि मां, त्राहि। शीघ्रमागच्छ, पुष्पकविमाने उपविश। सीते, ज्येष्ठे, वैदेही। ज्येष्ठे। अहो, किं जातं जटायो? अहो, किं जातं जटायो? वैदेहीं राक्षसेन्द्र रावणः अपहृतवान्। हा हा, क्षम्यतां राम, मया बहु प्रयत्नः कृतः, परन्तु अहं सीतां त्रातुं न शक्तवान्। हा, हन्त, मत्कृते निधनं गतं गृध्रस्य अन्त्यसंस्कारं करोमि। स गृध्रराजः कृतवान् यशस्करं सुदुष्करं कर्म रणे निपातितः। महर्षिकल्पेन च संस्कृतस्तदा जगाम पुण्यां गतिमात्मनः शुभाम्। यान्ति न्यायप्रवृत्तस्य तिर्यञ्चोऽपि सहायताम् अपन्तानां तु गच्छन्तम् सोदरोऽपि विमुञ्चते। नाटके भागं गृहीतवन्तः छात्राः समन्युः, पूर्णा, प्रज्ञा, अदिति, तेजसः, किशनः, सृजनः, विपुलः, प्रणवः च। धन्यवादः। नाटकस्य निर्देशनं कृतवती अस्ति अनुराधा भगिनी।